सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। राणाप्रतापस्य सामन्तेषु अन्यतमः अस्ति रघुपतिसिंहः। तं ग्रहीतुम् अकबरः बहुधा प्रयत्नम् अकरोत्। एकस्मिन् युद्धे रघुपतिसिंहः पराजयं प्राप्य अरण्यं श्रुतवान्। तत्रैव तेन स्वसामर्थ्यवर्धनाय प्रयासः कृतः। अत्रान्तरे तस्य पत्नी वार्तां प्रेषितवती यत् पुत्रः नितराम् अस्वस्थः, तस्य अन्तिमक्षणाः सन्निहिताः इति भाति इति। दिग्भ्रान्तः रघुपतिसिंहः अनुयायिभिः बहुधा निषिध्यमानः अपि गृहं प्रति प्रस्थितवान्। सः गृहम् आगच्छेत् इति जानन्तः मोगलसैनिकाः तस्य बन्धनाय अवसरं प्रतीक्षमाणाः आसन्। गृहसमीपे सः मोगलसैनिकैः गृहीतः अभवत्। रघुपतिसिंहः सेनापतिम् आकाशवर्माणम् अवदत्, अस्वस्थं पुत्रं द्रष्टुम् अवसरः दीयताम्। पुत्रदर्शनानन्तरम् अहं बन्धनम् अङ्गीकरिष्यामि, विश्वासघातं तु न आचरिष्यामि इति। रजपूताः विश्वासघातं न कुर्वन्ति इति जानन् आकाशवर्मा रघुपतिसिंहाय पुत्रदर्शनाय अनुज्ञां दत्तवान्। रघुपतिसिंहः पुत्रम् आतृप्ति दृष्ट्वा पत्न्यै औषधं धनं च दत्त्वा तया सह सुदीर्घसम्भाषणं कृत्वा बन्धनाय सज्जः सन् आकाशवर्मणः पुरतः उपस्थितः अभवत्। भोः, भवतः धैर्यं प्रशंसार्हं। भवादृशः वीरः बन्धनार्हः न। त्वरितम् इतः निर्गम्यताम् इति अवदत् आकाशवर्मा। रघुपतिसिंहः तस्मै कृतज्ञतां समर्प्य भवतः उपकारम् आजीवनं स्मरिष्यामि इति उक्त्वा अश्वम् आरुह्य ततः निर्गतवान्। रघुपतिसिंहस्य बन्धनं न कृतम् इत्यतः आकाशवर्मणः बन्धनं जातम्। एषा वार्ता रघुपतिसिंहेन अपि ज्ञाता। झटिति कारागारसमीपं गत्वा सः, मत्कारणतः आकाशवर्मणः बन्धनं जातं, सः विमोच्यताम्, मां बद्ध्वा कारागारे स्थापयन्तु भवन्तः इति निवेदितवान्। भवतः बन्धनं तु भविष्यति, किन्तु तस्य विमोचनं न भविष्यति। भवतोः उभयोः शूलारोपणं भविष्यति इति वदन् कारागारप्रमुखः रघुपतिसिंहं कारागारे स्थापितवान्। उभयोः शूलारोपणदिनं निश्चितम्। तस्मिन् दिने तौ वधस्थानं नीतौ। तावता कश्चन भटः आगत्य, अनयोः शूलारोपणं मास्तु इति राजाज्ञा अस्ति, राजा स्वयम् अत्र आगच्छन् अस्ति इति अवदत्। अचिरात् एव अकबरः तत्र आगत्य रघुपतिसिंहम् उद्दिश्य, भोः, वीरस्य तव धैर्यं, मित्रप्रीतिः इत्यादिकम् असदृशम्, अतः त्वां बन्धविमुक्तिं करोमि, त्वमसि इदानीं स्वतन्त्रः इति उक्त्वा तं बन्धविमुक्तं कृतवान्। ततः आकाशवर्माणम् उद्दिश्य, भवादृशः दयागुणसम्पन्नः धीरः मम सैन्ये अस्ति यत् तत् अहं महान्तं सन्तोषम् अनुभवामि। सर्वविधदण्डनात् मुक्तः अस्ति भवान् इति अवदत्। आकाशवर्मा रघुपतिसिंहः च तं कृतज्ञतापूर्वकं दृष्टवन्तौ।